श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं नवाधिकशततमः सर्गः। भ्रातरं निहतं दृष्ट्वा शयानं निर्जते रणे शोकवेगपरीतात्मा विललापविभीषण वीरविक्रान्तविख्यात प्रवीणनयको वितः कोविद महार्हशयन शयनोपेत किं शेषे निहतो भुवि निक्षिप्य दीर्घौ निश्चेष्टौ भुजावङ्गदभूषितौ मुकुटे नापवृत्तेन भास्कराकारवच्चसा तदिदं वीरसंप्राप्तं यन्मया पूर्वमीरितम् काममोहपरीतस्य यत्तन्न रुचितं तव यन्न दर्पात् प्रहस्तो वा नेन्द्रजिन्ना परे जनाः न कुम्भकर्णोति रथो न नातिकायो नरान्तकः न स्वयं बहुमन्येतास्तस्यो दर्कोपयमायमागतः गतस्येतु सुनीतानां गतो धर्मस्य विग्रहः गतसत्त्वस्य संक्षेपः सुहस्तानां गतिर्गता आदित्यः पतितो भूमौ मग्नस्तमसि चन्द्रमाः चित्रभानुः प्रशान्तर्चिर् व्यवसायो निरुद्यमः अस्मिन् निपतिते वीरे भूमौ शस्त्रभृताम्बरे किं शेषमिह लोकस्य गतसत्त्वस्य सम्प्रति रणे राक्षसशार्दूले प्रसुप्त इव पांसुषु धृतिभ्रबाल प्रसभाग्यपुष्पतपोबलशौर्यनि निबद्धमूलः रणे महान् राक्षसराजवृक्षः सम्मर्दितो राघवमारुतेन तेजो विषणः कुलवंशवंशः कोपप्रसादापरगात्रहस्तः इक्ष्वाकुसिंहावगृहीतदेहः सुप्तक्षिप्तौ रावणगन्धहस्ती पराक्रमोत्साहबीजृम्भिताचिनीः श्वासधूमः सबल प्रतापः प्रतापवान् संयति राक्षसाग्निर्निर्वापितो रामपयोधरेण सिंहर्षक्षलाङ्गूल ककुद्विषाणः पराभिजिघ्नन्दनगन्धवाः रक्षो वृषश्चापलकर्णचक्षुः क्षितीश्वरव्याघ्रहतो वसन्नः वदन्तं हेतुमद्वाक्यं परिदृष्टार्य निश्चयं रामशोकसमाविष्टम् इत्युवाच विभीषणं नायं विनष्टो निश्चेषः समरे चण्डविक्रमः अत्युन्नतमहोत्साहः पतितोऽप्यमशाङ्कितः यमशाङ्कितः पतितो अयमशाङ्कितः नैवं विनष्टा शोच्यन्ते क्षत्रधर्मव्यवस्थिताः बुद्धिमाशं समानाये निपतन्ति रणाजिरे येन सेन्द्रास्य तो लोकास्त्रासिता युधि धीमता अस्मिन् कालसमायुक्त न कालः परिशोचितुं नैकान्तविजयो युद्धे भूतपूर्वः कदाचन परैर्वा हन्यते वीरः परान् वाहन्ति संयुगे इयं हि पूर्वैः सन्दिष्टा गति क्षत्रिय सम्मता क्षत्रियो निहतः सङ्ख्ये न शोच्यैति निश्चयः तदेवं निश्चयं दृष्ट्वा तत्त्वमास्थाय किं विञ्चरः
यदिहानन्तरं कार्यं कल्प्यं तदनुचिन्तय समुत्वाक्यं तमुक्तवाक्यं विक्रान्तं राजपुत्रं विभीषण उवाच शोकसन्तप्तो भ्रातुर्हितमनन्तरम् योऽयं विमर्देष्व विभग्नभूर्वः सरैः समस्तैरपि वासनेवेन भवन्तमासाद्य रणे विभग्नो वेलामिवासाद्य यथा समुद्रः अनेन दत्तानि वनीपकेषु भुक्ताश्च भोगा विभृताश्च निभृताश्च भृत्याः धनानि मित्रेषु समर्पितानि वैराण्यमित्रेषु निपातितानि एषो हिताग्निश्च महातपाश्च वेदान्तगः कर्मसु चाग्र्यशूर एतस्य यत्प्रेतगतस्य कृत्यं तत्कर्तुमिच्छामि तव प्रसादात् सतस्य वाक्यैः करुणैर्महात्मा सम्बोधितः साधु विभीषणेन आज्ञापयामास नरेन्द्रसूनुः स्वर्गीयमाधानमदीनसत्त्वः मरणान्तानि वैराणि निवृत्तं नः प्रयोजनं क्रियतामस्य संस्कारो ममाप्येष यथा तव इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे नवाधिकशततमः सर्गः।